गणेशपुराणं क्रीडाखण्ड तृतीयोऽध्यायः देवान्तकस्य विजयः। कवच ततः प्रातः समुत्थाय गुरुं ध्यात्वा सभाज्य च स्मृत्वा नत्वा अखिलान् देवान् जग्मतुर्नैरृतीं दिशम् कृत्वा मूत्रपुरीषेतो दन्तजिह्वा विशोग्य च स्नात्वा सन्ध्यामुपास्यैत विष्टन् देवान् पुपूजतुः सम्पूज्य ब्राह्मणान् भक्त्या ददतुर्धनवाससी आज्यमालोक्य कांस्यस्थं ददतुर्ब्राह्मणाय तत् स दक्षिणं समालोक्य दर्पणं निर्मलं च परिधाय च वासांसि विचारं चक्रतुस्तुतो ज्येष्ठवाच अहं विजेष्ये स्वर्लोकान् वरदानान् महेशितुः मृत्युलोकं च पातालं जयत्वं तत्प्रसादतः। कवच एवं तौ निश्चयं कृत्वा विलोक्य शुभवासरम् एको ययो स्वर्गलोकं वायुवेगसमोजवे यातोऽमरावतीं तत्र भवञ्जाराममण्डलम् बद्ध्वा परिकरं तस्थौ शक्रस्य पुरतो बली कोलाहलो महानासीत् देवानां धावतां भृशम् कोऽयं कथं यातो कस्मात् इन्द्रसमीपतः घ्नन्तु बध्नन्तु सुदृढं दूरीकुर्वन्त्वमुं नरम् इति ते धावमानास्ते सर्वे तेन निराकृताः। उड्डीयोड्डीय सहसा निपत्य च पुनः पुनः तदुड्डानान्निपतिताः स्त्रीगर्भाश्च महाद्रुमाः कम्पिता पृथिवी सर्वा सपर्वतवनाकरा तदङ्गदीप्त्या श्यामास्ते जाता विबुधसत्तमाः यथा मयजितो मर्त्यो याति सद्यो विवर्णताम् तद्वत् तद्दर्शनात् सर्वे विवर्णत्वं गतासुराः। इन्द्रोऽपि विह्वलो जातो विवर्णश्च तदा मुने केचिद्दश दिशो याताः सन्नद्धा केऽपि चाभवन् केचित्तं शरणं याता अत्यधीरा सुराधमः तत इन्द्रश्चतुर्दन्तं वज्रहस्तसमारुहात् जगर्ज सुमहाभीमं च कम्पे भुवनत्रयम् किं पश्यत्येत्युवाचैनान् सन्नद्धान् सुरसत्तमान् पौरुषं क्व गतं तावत् यावत् अत्रागतोऽसुरः ततस्ते पुरतो जग्मुः सङ्ग्रामाय कृतोद्यमाः सद्योत्सुकान् सुरान् प्रेक्ष्य प्रोचे देवान्तको हरिम् किमर्थं श्रमसे शक्र विचारय वरान् मम अन्तको भयसन्त्रस्तः पलायन परोगतः तृणप्रायं तु ते वज्रं मन्येऽहं शङ्कराज्ञया
मच्वासात् सर्वतो यान्ति देवास्त्वदृष्टिवर्तिनः श्रूयतामद्वच शक्र साम्नैव दीयतां मम पदानि स्वाणि सर्वाणि स्थीयतां यत्र कुत्रचित् अन्यथा सकलं हित्वा वृथा मृत्युं प्रयास्यसि देवान्तकेति मन्नाम न जानासि कथं सुर कवच इति तद्वचनं श्रुत्वा बिभिदे हृदयं हरिः शक्रस्य च मुखादग्निः प्रबलो निर्गतो बहिः अतितप्ते यथा तैले जलपाताद्यथा भवेत् तत ऊचे महेन्द्रस्तं क्रोधावेशसमन्वितः त्वादृशा कति कति न निहता दानवामया त्वमिदानीं वराद्गर्वादागतोऽस्य सुराधमा वज्रपात्तद्धतो नूनं धरण्यां निपतिष्यसि अन्यपद प्रधानो हि समासो नाम्नि ते बली ततः शक्रो हनत्तं तु वज्रेण दृढमुष्टिना वज्रं तच्च तथा भिन्नम् आमभाण्डं च्युतं यथा देवान्तको चिन्नरो मातिष्ठदाजोनिराकुलः ततोऽसौ मुष्टिना पृष्ठे जघानसुरसत्तमम् तेनासौ पतितो भूमौ वाताहत इव द्रुमः पौरुषं तस्य बुद्ध्वैव पपालबलसूदनः अधावत् वेगतपृष्ठे सिंहो मृगगणानिव व्याधाय भीषणं वक्त्रं फलन्तं तमोवाच सः पलायसे किमधुना वल्गणा क्व गता तव सम्मुख भव शक्रत्वं सर्वदेव गणैः सह असम्मुख पलायन्तं नह्यन्ति वीरसत्तमः स्वयं तत्पुरतो भूत्वा मारयामास तान् सुरान् मुखे च पेटिकां दत्त्वा गतासूंस्तानपातयेत् भ्रामयित्वा ततश्चैकं पोतयामास भूतले लत्तया मुष्टिना कांश्चेत् कुर्पराघाततोपरान् कण्ठे गृह्येत् प्राणघातं चकर्ष चापरान् सुरान् केषाञ्चिज्जानूनि भीत्वा केषांश्चिच्च भुजावपि ऊरुयुग्मं च केषांश्चिक्षेप दूरतोपितान् उत्ताना पतिता केचित् केचिन्युब्जास्तथा सुराः केचिन्मुखप्रहारं च चक्रुर्गन्तुं मनीश्वराः केचित्तु तर्कयामासुर्मनसा दुःखितेन च अकस्मात् प्रलयं किं नो प्रारभ जगदीश्वरः सुविशीर्णा सुरा सर्वे गजासिंहार्दिता यथा ततः स्वयं जगर्जाशो जयशाली सुरान्तकः यथा मेघेषु गर्जत्सु गर्जते बर्हि मण्डलीं भास्करीं भास्करस्त्यक्त्वा यातो दूरतरं ततः सर्वेऽपि पप्पलुर्देवास्त्यक्त्वा स्वस्वपदानि च ततः स्वयं शक्रपदे तस्थो निर्भयचेतसा
सर्वे सुरा गताहैम गिरिगह्वरमुत्तमम् कन्दमूलफलान्यादन् निन्युर्दुःखेन वासरान् ततो गुर्भूतलादिभ्यो संख्यया दैत्यदानवाः चक्रुर्नानाविधैर्द्रव्यैर्नानातीर्थाह्रतैर्जलैः नानर्षिमन्त्रनिचयैरभिषेकं सुरान्तके शङ्खभेरी मृदङ्गादि दुन्दुभीनां च निस्वनैः ऊचुस्तं स्वामीनं दैत्य स्वादृग्दैत्यकुलेन च जातो वा भविता वापि भवानाज्ञां करोतु नः कवच एवमेकाकिना तेन जिताशक्रपुरोगमाः राज्यं चक्कर देवानामरक्षश्चामरावतीं ततो यात्सत्यलोकं स दैत्यकोटिसमन्वितः ब्रह्मोऽपि प्रययौ तत्र यत्र देवा पुरागताः तत्रैकं नायकं स्थाप्य वैकुण्ठमगमच्च ब्रह्मणो याणमारुह्य कदाचिच्चाक्रमेव च लक्ष्म्या सह ततः पूर्वं क्षीराब्धिमगमद्धरिः अत्याप्तं परमं दैत्यं तत्र स्थाप्य व्यचारयत् किं मया न जितं दैत्य ब्रुवन्तो यामि तत्र वे ते ब्रुवन्नैव शेषोऽस्ति देवानां विषय क्वचित् लोकपालपदे स्थाप्य नानादैत्यान् जनस्य च निरातङ्को निरुद्योगः संरक्षस्वामरावतीम् इत्यमात्यवच श्रुत्वा मुदा परमयायुतः देवान्तकश्चकारासो तद्वाक्यं सम्यगीरितम् देवान्तकश्चकारासो तद्वाक्यं सम्यगीरितम् इति श्रीमन्महागणेश्वरे महापुराणे क्रीडाखण्डे तृतीयोऽध्यायः।